జగద్యోని మహాత్మనః నామ్నా కిం కి సముద్దేశ్యం వక్షామవ్యక్తయోనినః వరదస్య వరేణ్యస్య విశ్వరూపస్య ధీమతః నామ్నా కిం కి సముద్దేశ్యం విశ్వరూపస్య ధీమతః శృణు నామ్నాం జయం కృష్ణ యదుత్తం పద్మయోనినః దశనామ సహస్రాణి యాన్యాః ప్రపితామహః తాని నిర్మధ్య మనసా దద్భోగృతమివో ధృతం గిరేసారం యథా మధు ఘృతాసారం యథా మందః తదైతస్సారమద్భుతం సర్వపాపాపహమిదం చతుర్వేదసమన్వితం ప్రయత్నేనాధిగంతవ్యం ధార్యం చ ప్రయతాత్మనా రక్షోఘ్నం పవనం మహత్ ఇదం భక్త్యాయ దాతవ్యం శ్రద్ధయ నాస్తికాయ చ నాశ్రద్ధదాన రూపాయ నాస్తికాయ జితాత్మనే యశ్చాభ్యసూయతే దేవం కారణాత్మానమీశ్వరం సకృష్ణ నరకం యాతి సహ పూర్వై సహాత్మజైః ఇదం ధ్యానమిదం యోగమిదం ధ్యేయమనుత్తమం ఇదం జప్యమిదం జ్ఞానం రహస్యమిదముత్తమం యం జ్ఞాత్వాత్యంతకాలేపి గచ్ఛేత పరమాం గతిం పవిత్రం మంగళం మేధ్యం కళ్యాణమిదముత్తమం ఇదం బ్రహ్మా పురా కృత్వా సర్వలోక పితామహః సర్వస్తవానాం రాజత్వే దివ్యానాం సమకల్పయత్ తదా ప్రభృతి చైవాయాం ఈశ్వరస్య మహాత్మనః స్తవరాజయతి ఖ్యాతో జగత్యమర పూజితః బ్రహ్మలోకాదయం స్వర్గే స్తవరాజోవతారితః యతస్తండిహి పురా ప్రాప్య తేన తండి కృతో భవేత్ స్వర్గాచ్చైవాత్ర భూలోకం తండినాహ్యవతారితః సర్వమంగళమాంగళ్యం సర్వపాప ప్రణాశనం నిగదిష్యే మహాబాహోస్తవానాముత్తమం స్తవం బ్రహ్మణామపి యద్బ్రహ్మ పరాణామపి యత్పరం తేజసామపి యత్తేజ తపసామపి యత్తపః శాంతానామపి యశ్శాంతో ద్యుతీనామపి యద్యుతిః దాంతానామపి యో దాంతో ధీమతామపి యా చ ధీః దేవానామపి యో దేవా ఋషీణ
भवन्ति यतः पुनः सर्वभूतात्म भूतस्य हरस्यामित तेजसः अष्टोत्तर सहस्रं तु नाम्नां सर्वस्य मे शृणु अष्टोत्तर सहस्रं तु नाम्नां सर्वस्य मे शृणु यत् श्रुत्वा मनुज व्याघ्र सर्वान् कामानवाप्स्यसि यत् श्रुत्वा मनुज व्याघ्र सर्वान् कामानवाप्स्यसि इति श्री शिवसहस्रनामस्तोत्र पीठिका समाप्ता ॐ श्री शिवसहस्रनामस्तोत्रम् ॐ स्थिरः स्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चन्नी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतश्चाश्वतो ध्रुवः श्मशानवासी भगवन् खचरो गोचरोदनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा प्रसादो नीललोहितः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयं भूतो आदिरादिकरो निधिः सहस्राक्षो विशालाक्ष केतुर्ग्रहो ग्रहपतिर्वरः चन्द्रसूर्यस्य निः केतुर्ग्रहो ग्रहपतिर्वरः आदिरन्तो नयः कर्ता मृगबाणार्पणो नघः महातप घोरतपा अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महावीर्यो महारेता महाबलः सुवर्णरेता सर्वज्ञ सुबीजो बीजवानः दशबाहुस्त्वनिविशो नीलकण्ठ उमापतिः विश्वरूपस्वयं श्रेष्ठो बलवीरो बलोगणः
वासाः कामयेव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धम्मी बाणहस्तः कपालवान् असने सदग्ने खड्गे तेजस्तेजस्करो निधिः मुष्णेशी च सुभद्रश्च बुधग्रो विनतस्तदा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपर्ध्यपि ऊर्ध्वनेता ऊर्ध्वलिङ्गो ऊर्ध्वसायी नभस्थलः त्रिजटी क्षीरवासाश्च रुद्रसेनापतिर्विभुः अहश्च नो नक्तं चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः महानादः सर्वकामश्चतुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पानो नित्यो निहो निरालयः सहस्रहस्तो विजयो व्यवसायो यतन्द्रितः अधर्षणो दर्शनात्मा यज्ञः कामनाशकः दक्षया सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोर्ध्वो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधः वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महासनः विश्वक्षेनो हरिर्यज्ञः संयुगपीडवाहनः तीक्ष्णतापश्च हर्यस्वः सहायः कर्मकालविते विष्णुप्रसादितो यज्ञसमुद्रो बडबामुखः हुतासनसहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयकालविते ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्तगो बली वैणवीपणनीतानि कलिकालकटङ्कटः नक्षत्रविग्रहमतिः गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वतोमुखः
विमोचनस्तु शरणो हिरण्यकवचोद्भवः मृणयो बलचारी च पहिचारी श्रुतस्तदा सर्वतूर्यनिनादी च सर्वतोद्यपरिग्रहः व्याढरूपो गुहामासी ग्रहमाली तरङ्गवित् त्रिदशः कालदृक्तर्मा सर्वबन्धविमोचनः बन्धनस्य सुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो सर्वसाधु निषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववासो सर्वचारी दुर्वासा वासवो मरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षस्य विजयाक्षो विशारदः संग्रहो निग्रहः कर्ता सर्वचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहणिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपदृक् सर्वकामप्रदश्चैव सर्वदः सर्वतो मुखः आकाशनिर्विरूपश्च निपातो ह्यवसः खगः रौद्ररूपोऽंसुरादित्यो बहुरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियवासी उपदेशकरो करः मुनिरात्मा निरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो अश्वद्धोऽर्थकरो यशः वामदेवश्च वामश्च प्रादक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्ठीभावो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तावृत्तकरस्ताला मधुर्मधुबलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रित पूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारे निहन्ता च कालो ब्रह्मापितामहः चतुर्मुखो चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावः
बीजाध्यक्ष बीजकर्ता आध्यात्मानुगतो बलः इतिहासः संकल्पश्च गौतमो धनिजागरः दम्भो ह्यदम्भो वैदम्भो वस्यो वसकरः कलिः लोककर्ता पशुपतिः महाकर्ता ह्यनौषधः अक्षरम् परमं ब्रह्म बलवान् चक्रयेव च नीतिर्य नीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो धत्व मित्रजिते मंत्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वसीकरः अग्निज्वालो महाज्वालो यतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तदाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्तिभावश्च भागी भागकरो लघुः बुत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तपो महाकर्णो महाष्ठश्च महाहनुः महानाशो महाकम्भुर्महाग्रीव श्मशानभाक् महावक्ष महोरस्थो ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठस्य महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वा महामुखः महानभो महारोम महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अधर्वशेषः सामान्य ऋक्सहस्रामिदेक्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तदा अमोघार्धः प्रसादश्च अभिगम्य सुदस्य नः उपकारः प्रियः सर्वः कनकः काञ्चनक्षविः नाभिर्नन्दिकरो भावः पुष्करः स्तपति स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो
भूतस्तरुर्गणः लोकपालस्तधानोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः गन्धर्वो यदिति स्ताक्षात् सुविज्ञेयः सुशारदः परस्वधायुधो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञकारिः सकामारिः महादंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोदनः अमरेश महादेव विश्वदेवः सुरारिः अहिर्भुज्यो निलाभश्च चेकितानो कविस्तथा अजैकपाच्यकापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः कन्दो वैश्रवणास्तदा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुः यमा सविता रविः उषङ्गुश्च विधाता च मां धाता भूतभावनः विभुर्वन्न विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भः चन्द्रवक्त्रोऽनिलो नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचं चरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेव सुखासक्तः सदसत् सर्वरत्नविदे कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः सारग्रीवो महाजक्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थः छन्दो व्याकरणोत्तरः सिंहनादः सिंहदष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जलत्कालः कालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपति अहोरात्रमने
sahita sarva bhutanam nilayascha vibhurbhavah amoghas samyato hyasvo bhojanah pranadharanah dhrutiman matiman dakshah shatrudascha yogadhipah gopali gopatir gramo gocharma vasano harihi hiranyabahuscha tadha guhapalah pravesekah prakrushtarir mahaharsho jitakamo jitendriyah gandharascha subhasascha tapasakto radirnarah mahagito mahanrutyo apsarogana sevitah mahaketur mahadhatur naikasanucharascharah avedaniya adeshah sarvagandha sukhavah toranastarano vatah paradhipati khecharah samyogo vardhano vruddho ativruddho gunadhikah nityatma sahayascha devasurapati patihi yuktascha yuktabahuscha devo divisuparvana ashadascha sushadascha druvodharino harah vapura vartamanebhyo vasusreshtho mahapadah shirohari vimarsascha sarvalakshana lakshitah akshascha radayogi cha sarvayogi mahabalah samamnayah tirthadevo maharadhah nirjivo jivano mantrah subhaksho bahukarkasah ratna prabhuto raktambo mahanavanipanavite moolam vishalohyamruto vyakta vyaktastaponidhih arohanodhirohascha siladhari mahayasah senakalpo mahakalpo yogo yogakaro harih yugarupo maharupo mahanagah novadhah nyaya nirvapanah padah pandito hyachalopamah bahumalo mahamalah sasi harisulochanah vistaro lavanah kupastriyugah safalodayah trinetrascha vishannambho manividdho jatadharah bindurvisargah sumukah sarasarvayudhah sahah nivedanah sukhajatah sugandharo mahadhanuh gandhapani cha bhagavan uttanah sarvakarmanam mandhano bahulo vayuh sakalah sarvalochanah talastalah karastali urdhvasamharano maham kshatram suchatro vikhyato lokah sarvasrayah kramah mundo virupo vikruto
गंडी कुंडी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्मात्मा शतघ्नि पाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपदैकात्मा तिग्मतेज स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिः अन्तरात्मा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहास्रग्मी नीलमौळिः पिनाकभृते उमापते उमाकान्तो जाह्नवी धृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः जत्रुहा श्वेतपिङ्गळः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्त्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोमृषेश्वरः साध्यर्षिः वसुरादित्यो विवस्वान् सवितामृतः व्यासः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कला काष्ठालवामात्रा मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजम् लिङ्गमाद्यः सुनिर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणम् आह्लादनं चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजो मरः वीर्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो
sarva devasta pomayaha suyukta sobhano vajri prasana prabhavo vyayaha guhaha kamto nija sargaha pavitram sarva pavanaha srungi srunga priyo babru raja rajo niramayaha Abhirama suragano virama sarva sadhanaha lalatakshu visvadevo harino brahma varchasaha tavaranam patischeva niyamendriya vardhanaha siddhartha siddha bhuta dho chimtyasa व्रताधिपः परं ब्रह्मा भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् इति उत्तरपीठिका यथा प्रधानं भगवान् इति भक्त्या स्तुतो मया यं न ब्रह्मादयो देवा विदुस्तत्वेन नश्यः स्तोतं यमर्च्यं वंद्यं च तत्प्रोष्यति जगत्पतितं भक्त्या त्वेवं पुरस्कृत्य मयो यज्ञपतिर्विभुः ततोऽभ्यनुज्ञा सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना एतदि परमं ब्रह्मपरं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः स्तूयमानो महादेवः स्तुत्यते नियतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तदैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिका श्रद्धधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्नमीसानां परं देवं सनातनम् कर्मणा मनसा वाचा भावेनामित तेजसः शयाना जाग्रमाणश्च प्रजन्नुपविशस्तदा उन्मिषन्निमिषश्चैव चिन्तयन्तः पुनः पुनः शृण्वत श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तस्तूयामानश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिः अनन्या सर्वभावतः भाविनः कारणं चास्य सर्वमुक्तस्य सर्वदा एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्ना निर्मला रुद्रे भक्ति
भक्तिरव्यभिचारिणि तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्ति परां सिद्धिं तद्भावगतचेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रपन्नवश्च नो देवः संसारात् तां समुद्धरेत् एवमन्ये विकुर्वन्ति देवाः संसारमोचनम् मनुष्याणां हृदे देवं नान्याशक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासास्तुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयात् गीयते च स बुद्धेता ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत् पठन्ति एकभक्त्या तु शङ्करे व्रजन्ते तां गतिं तथा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्जमेकं चरेद्भक्तः प्राप्नुयादीक्षितं फलम् एतद्रहस्यं परमम् ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तं विभागमत् महता तपसा प्राप्तं तण्डिना ब्रह्मसद्मने तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् अहवैवस्वतो यमः मार्कण्डेयाय वार्षेया नाचिकेतोऽभ्यभाषतः मार्कण्डेयान् मया प्राप्तो नियमेन जनार्दनः तवाप्यहममित्रघ्नस्तवम् दद्याङ्क्य विसृतं स्वर्गमारोग्यमायुष्यं धन्यं वीरेण सम्मितम् न्यासविघ्नं विकुर्वन्ति दानवा यक्ष राक्षसाः पिशाचाया तु धाना वा गुह्यका भुजगापि यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्ष्यं तु सोऽस्वमेध फलं लभेत् अभग्नयोगो वर्ष्यं तु सोऽस्वमेध फलं लभेत् सोऽस्वमेध फलं लभेत् Oh,